य आपो भवन्तु पीतये संयोरविस्रावन्तु नः अक्षु मे सोमो अब्रवीदन्तरविश्वानि भेषजा अग्निं च विश्वसम्भुवम् आपः प्रणेत भेषजं वरोदं तन्मे मम योग्यसूर्यं दृशेम सन्न आपो धन्वन्या समोसन्त्वनोऽप्याः सन्नः कनित्रिमा आपः समुया कुम्भ प्रेता शिवानः सन्तु वार्षिके स्तुता मया वरदा वेदमाता प्रचोदयन्तां पावमाने द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिं द्रवीणं ब्रह्मवर्चसं मह्यं दत्त्वा भ्रातद ब्रह्मलोकम् ॐ शान्तिर्भवतु श्रीमहागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीरण्यर्वाभ्यां नमः श्रीपुरन्दराभ्यां नमः मातापितृचरणेभ्यो नमः इष्टदेवताभ्यो नमः प्रदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः वेदकर्मप्रधानदेवताभ्यो नमः बुद्धिसहिताय श्रीमन्महागणाधिपतये नमः शिवाय नमः विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरं सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणो हिरीये परार्धे विष्णुपदे श्रीश्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगं शरणे भूरिलोके जम्बुद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तान्तर्गतो हिमालयदेशे भद्रिकारण्ये केदारखण्डे मायापुरीमण्डले दक्षप्रजापतिक्षेत्रे भागीरथ्याः पश्चिमदिग्भागे गिरीशानन्द आश्रमे सिद्धसन्तमहापुरुषाणां तपस्कर्यां सूरद्गिरिबङ्गला आश्रमे विक्रमसगे बौद्धावतारे कालयुक्तनाथ संवत्सरे श्रीसूर्ये उत्तरायणे वसन्तऋतौ महामाङ्गल्यप्रदमासोत्तमे मासे पुण्यभविष्ये मासे वैशाखमासे शुभे पक्षे अद्य अक्षयतृतीयायां शुभपुण्यतिथौ वद्यमासरावासरस्तु घटुवासरे रोहिणी नक्षत्रे वृषभराशिस्थिते चन्द्रे मेषराशिस्थिते श्रीसूर्ये वृषभराशिस्थिते देवपुरौ शेषेषु ग्रहेषु यथा यथा राशिस्थानस्थितेषु तत्सु एवं ग्रहगुणकरा विशेषेण विशिष्टायां शुभपुण्यतिथौ गोत्रः अच्युतगोत्रोत्पन्नः स्वाभिवर्याः नारायणो अहम् आत्मनः श्रुति स्मृतिपुराणोक्ता पुण्यफलप्राप्त्यर्थं आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं जन्मकुण्डल्यामेके चित्तविरुद्धचतुर्थाष्टमद्वादश स्थानस्थितपूरग्रहाः सूचितं सूचिष्यमानं च तद्दोषपरिहारार्थं सद्यः आरोग्यता प्राप्त्यर्थम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् त्वामाश्रितानां त्वामाश्रितायाश्रयतां प्रयान्ते सद्यः आरोग्यता विशेषतः साम सदाशिव महादेव प्रीत्यर्थं प्रसन्नार्थं च अद्य संन्यासपट्टाभिषेक महोत्सव ततोपलक्ष्ये साम सदाशिव महारुद्र प्रसन्नार्थं ब्राह्मणद्वारा लब्धोपचार द्रव्यैः पूजन पूर्वकं रुद्राभिषेकाख्यम् अहं कारयिष्ये। तत्रादौ निर्विघ्नता सिद्ध्यर्थं महागणपति पूजनं स्थापित देवानां पूजनं च कारयिष्ये। ओम मा गणानां त्वा गणपतिगो हवामहे प्रियाणां त्वा प्रियपतिगो हवामहे निधीनां त्वा
पतिगो हवामहे वसो मम आहमजानि गर्भधमात्मजासि गर्भधम् अम्बे अम्बिकेऽम्बालिके नमानयति कश्चन सस्य स्वकः सुभद्रिकां लीलवासिनीं सिद्धिबुद्धिसहिताभ्यां गणेशाम्बिकाभ्यां नमः भगवत्यै अम्बिकायै नमः ध्यायामि ध्यानार्थे आसनार्थे पुष्पं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यम् अर्घ्यान्तेनात्मनीयं जलं समर्पयामि गंगे च यमुने चैव गोदावरी स्नानार्थं प्रतिगृह्यतां पञ्चनद्याः सरस्वतीमपि यन्ति सस्रोतसः सरस्वती तु पञ्चदासो देशे भवत्सरितः गणेशाम्बिकाभ्यां नमः स्थापितदेवताभ्यो नमः पयादिपञ्चामृतस्नानान्ते शुद्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि वस्त्रोपवस्त्रार्थं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतिर्जस्सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं बलमस्तु तेजः यज्ञोपवीतां ते आत्मनीयं जलं समर्पयामि चन्दनादिभिः सम्पूज्य ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि नित्यं सत्यं वच्मि अवत्वं माम् अववक्तारम् अवस्त्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् पुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तिष्ठति सर्वं जगदिदं तयमेष्यति सर्वं जगदिदं तय प्रत्येति त्वं भूमिरापो नलो निलो नभः पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं पूर्वस्वरों गणादि पूर्वनाद्य वर्णादि रूपं पूर्वरूपं मकारो मध्यमरूपं मनुस्वारस्यान्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता गायत्री छन्दः देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणां रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवास रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितां भक्तां लंबोदराय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः स्थापितदेवताभ्यो नमः विलेपनार्थे चन्दनम् अलङ्करणार्थे दान् पूजार्थे पुष्पं पुष्पमालां दुर्वाङ्कुरान् बिल्वपत्रं सौभाग्यद्रव्यं पुष्पवासं च समर्पयामि नैवेद्यं निवेदयामि आत्मनीयं जलं समर्पयामि विशेषार्घ्यः रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक भक्तानाम भयंकरता भवानवा द्वैमातुरकृपा सिन्धो साणमातुरकृज प्रभो वरदस्त्वं वरं देहि वाञ्छितं वाञ्छितार्थद अनेन सफल अर्घ्येण फलतो अस्तु सदा मम श्रीमन्महागणाधिपतये नमः विशेषार्घ्यं समर्पयामि लंबोदराय सकलाय जगद्विदाय नागाननाय सुतयज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भूरिभुक्तेतुः
यूयं ब्रह्मा वरुणेन्द्र रुद्रमरुद्धास्तुन्वन्तिदेव्यस्तवै वेदैः साङ्गपरक्रमोपनिषदैर्गायत्र्या पश्यन्ति योगिनो यस्यान्नविदुष्यासुरगणा देवाय प्रार्थना पूर्वक नमस्कारान् समर्पयामि पूजयामि साम्बिके समन्वित स्थापित देवता प्रियस्तान्नमः असन्न्यासः इव प्रवयामुचिहानाः प्रभानवः श्रद्धेनाकवच्चा शिरसे स्वाहा मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमुनिम्मा कविकोशं राजमतिदिञ्जनानामासन्नापात्रं जनयन्त देवाः शिखायै उषटो वर्माणि ते वर्मणा साधयामि सोमस्वा राजामृतेनानुवस्तां पुरोर्परीयो वरुणस्ते कृणो सुजयन्तन्वानुदेवा वदन्तु कवचाय विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वस्पाद सम्भाव्यामति सम्पद्वैर्यावा भूमि जनयन् देव एकः प्रत्रयाय वंशटमानस्तो केतनये मान आयुकिमानो गोकुमानो अश्वे कुरीरिकः मानो वीरानुतभाविनो बलीरे हनुमन्तः सदर्वाहवामहे अस्त्राय पट ध्याये नित्यं महेशं प्रजतगिरिनिभं चारुचन्द्रावतं सम्प्रज्ञाकल्पोज्ज्वलाङ्गं परशुमृगवराभिर्जितं प्रसन्नं पद्मासीनं समन्तास्तुतवर्गणैर्व्याघ्रकृत्यं विश्वाद्यं विश्ववद्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्र ॐ नमः शिवाय नमः ध्यायामि ध्यानार्थे आसनार्थे बिल्वपत्रं समर्पयामि ओम नमः पार्वती पतये आत्मनीयं सर्वांगे सुस्नानीयं जलं समर्पयामि ओम जामि कुंगिरिसंतहस्ते विभर्गस्तावे शिवांगिरत्रां गुरुमाहि कोशे गुरुपञ्जगता शिवेन वचसात्वा गिरिसाक्षात् वदामसि रतानः सर्वमिज्जागता स्मग्गो सुमना असत अध्यवोचदति वक्ता प्रथमो दैव्यो विकका आयुष सर्वाञ्जं भयं सर्वांश जातु धान्यो धराचिः पराशुभा सदाशिवाय नमः पाद्यं अर्घ्यम् आत्मनीयं सर्वांगे सुस्नानीयं जलं समर्पयामि सरस्वती नर्मदे सिन्धु कावेरी प्रभृति पंचामृत स्नानम् ओम मापायाः पृथिव्यां पयो गदे उभयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यं ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्नानान्ते आत्मनीयं जलं समर्पयामि स्नानं सुरवीरो मुखाकरप्रण आयो गुहितारिकता सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
शुद्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि मधुस्नानम् ॐ मधुपातारेताय ते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्धवो मधीः मधुनक्तमुतो गसो मधुकट्पार्थिवग्गुरजः मधुयौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमावस्तु सूर्यः माध्वीर्गावो भवन्तु नः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मधुस्नानान्ते शुद्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि पूरासा मधुवाय सद्गो सूर्ये सन्तर्गो समाहितम् अपापूरासस्य जोरसस्ताङ्गो गृह्णामुत्तममुपयामनहितो शीन्द्राय वा जुष्टान् गृह्णाम्ये कते ज्योतिरिन्द्राय वा जुष्टतमम् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् भगवते साम्बतदाशिवाय नमः शर्करा स्नानं समर्पयामि शर्करा स्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गात्मनीयं जलं समर्पयामि पञ्चनद्याः सरस्वतीमपि सस्रोतसः सरस्वती तु पञ्चदाशो देशे भवत्सरिता पयादि पञ्चामृत स्नानं समर्पयामि पयादि पञ्चामृत स्नानान्ते शुद्धोदक स्नानान्ते आत्मनीयं जलं समर्पयामि केसरयुक्त चन्दन स्नानम् ॐ मा गन्धद्वारा दुराधर्षा नित्यपुष्टा करीषिणी ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रिया ॐ गन्धद्वारा दुराधर्षा नित्यपुष्टा करीषिणी ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रिया तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् केसरचन्दन स्नानं समर्पयामि शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते आत्मनीयं जलं समर्पयामि ॐ रोगानशेषान्यपहांसितुष्टारुष्टारुगामान् सकलानभीष्टान् त्वामाश्रितानां त्वामाश्रितायाश्रयतां प्रयान्ति ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् भगवते साम्बतदाशिवाय नमः गिलोयजलेन स्नानं समर्पयामि शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते आत्मनीयं जलं समर्पयामि गर्भोदक स्नानम् हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुदे मार्गस्मै देवाय हविकाविधेम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् भगवते साम्बतदाशिवाय नमः गर्भोदक स्नानं समर्पयामि गर्भोदक स्नानान्ते शुद्धोदक स्नानान्ते आत्मनीयं जलं समर्पयामि लवङ्गोदक स्नानम् ॐ सजोखा इन्द्र सगणो मारुद्भिः सोमं पिबं प्रतरा सूरा विद्वान्नाजहि सकरूम्रममृधो नुदस्वाथा भयं कृणुहि विश्वातो नः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्
समस्त अरिष्ट विनाशद्वारा भगवते साम्बतदाशिवाय नमः लवंगोदकस्नानं समर्पयामि लवंगोदकस्नानान्ते शुद्धोदकस्नानं शुद्धाङ्गाचमनीयं जलं समर्पयामि सुगन्धितस्नानम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुदः भगवते साम्बतदाशिवाय नमः सुगन्धितस्नानं समर्पयामि सुगन्धितस्नानान्ते आचमनीयं जलं समर्पयामि हरिद्रा उदकस्नानम् ॐ ऊर्ध्व ऊपुण ऊताये तिष्ठा देवो न सविता ऊर्ध्वोपाजस्य सनिता जजञ्जिभिर्वागद्भिर्विवया तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् उद्वर्तनस्नानं समर्पयामि उद्वर्तनस्नानान्ते शुद्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि भस्मोदकस्नानम् ॐ मा प्रासुर्य भस्मानाजो निवापश्च पृथिवीमग्ने सद्गो सृज्याम प्रेभिष्टवान् ज्योतिकुमान् पुनरासदाः भगवते साम्बतदाशिवाय नमः भस्मोदकस्नानं समर्पयामि भस्मोदकस्नानान्ते शुद्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि स्वाङ्गन्धर्वाकरौ स्वामिन्द्र स्वां बृहस्पति वामोपदे सोमो राजा विद्वा भगवते साम्बतदाशिवाय नमः गन्धोदकस्नानं समर्पयामि गन्धोदकस्नानान्ते शुद्धोदकस्नानान्ते आत्मनीयं जलं समर्पयामि पाटलपुष्पोदकस्नानं थोड़ी देर के बाद ॐ मा सदा सस्पति मदभूतं प्रियमिन्द्रस्य काम्यं मा सनिं मेधामय श्रीखद्गुसुवाहा जां मेधान्देवगणाः पितरश्चोपासते दयामामधिया मेधायाग्ने मेधाविनं कुर्वाहा मेधान्मे वरुणो ददातु मेधामग्निः प्रजापतिः मेधामिन्द्रस्य वायुश्च मेधान् धाता ददातु मे स्वाहा इदं मे ब्रह्माक्षतरम् श्रियामश्नुतां मामयि देवा दधतु श्रियामुत्तमान् पश्यै ते स्वाहा रोगादिदारिद्र्यं पापक्षुदमृत्यमाः भयशोकामनस्तापा नश्यन्तो मम सर्वदा पाटलोदकपुष्पोदकस्नानं समर्पयामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् शुद्धोदकस्नानं सकलपूजनार्थे गन्धपुष्पाणि सम्पूज्य ॐ सौराष्ट्रे सोमनाथ श्रीशैले मल्लिकार्जुन जैन्यां महाकाल ओंकारं मलेश्वर वरल्यां वैद्यनाथं च डाकिन्यां भीमशङ्कर सेतुवन्देषु रामेशं नागेशं गारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं कृष्णेशं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति साम्बतदाशिवाय नमः शुद्धोदकस्नानं समर्पयामि
यश्छन्दसा वृषभो विश्वरूपः छन्दोऽक्षमृतात् सम्बभूव समेन्द्रो मेधया शृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभया भूरिविश्रुवं ब्रह्मणत्वसोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः ॐ मेधादेवी दुसमाला नागात् विश्वासे भद्रासु मनस्यमाना त्वया दुष्टा मुदमाना दुरुक्ता बृहद्मदेव विदते सुवीराः त्वया दुष्टर्वसद्भवति देवि त्वया ब्रह्मागतस्वेरुतत्वया त्वया दुष्टर्विन्दते मेधामनिन्दो दधातु मेधादेवी सरस्वती मेधा मेऽस्मिनामुपादत्ता पुष्करस्य अप्सरासु तया मेधा गन्धर्वेषु च यन्मनः दैवे मेधा सरस्वती सा मा मेधा सुरभेदुतता गुस्वाहा आमा मेधा सुरभे विश्वरूपा हिरण्यवर्णा जगति जगम्या पूजस्वती पयसा पिम्बमाना सा मा मेधा सुप्रत्येकादु सन्तां मयि मेधा मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो प्राजो दधातु ॐ शिवाय नमः। सकल पूजनार्थे सर्वोपचारार्थे गन्धपुष्पाणि रुद्राक्षमालां समर्पयामि नमस्करोमि। पहले महाराज की नमस्ते रुद्रामन्यवभूतो कालिकाले नमः बाहुभ्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी दया सन्वासं तमया गिरिशन्ताभिजाकसीः जामि गिरिशन्तहस्ते विवर्तस्तावे शिवां गिरिधतां गुरु माहि कोशीः पुरुकं जगत शिवेन वचसा त्वा गिरिशान् वदामसि यथा नः सर्वं जगदयुष्मको सुमना असत धियावो जगदिवक्ता प्रथमो दैव्यो विकका अहिंसा सर्वाण्यं भयं सर्वाश्च जातु धान्यो धराचिः पराशुभ असौ जस्ताम्रो अरुणमुत गुरुः सुमङ्गलः ये चैनको रजा अभितो दिक्षुधृताः सहस्रशो वैका मुहेण वीमहे असौ योगसर्वति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नुदः जः सविष्टो विडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके अतो ये अस्य सुवानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमुभयोराज्ञो जाम्मा जास्यते हस्तैकमः पराता भगवो वप प्रियं धनुः कपतिनो विशल्यो मानवा उदम् अनेशन्नस्य जातिकव आभुर्स्य निगं गतिः चाते हेतिर्मे दृष्टमहस्ते बभूवते धनुः तयास्मान् विश्व
उत्तमयस्मया परिभुजा परिते धन्वनो हेति तस्मान् प्रणतो विवादः स्तवारे अस्मन्निधेहितं मा अवद्यनश्वको सहस्राक्षसते कुधे निषेव्यकल्याणामुपाशिवो नः सुमना भव नमस्त आयुधाय नागताय उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मानमुक्षन्तमुतमानमुक्षितं मानोपधेः पितरं मोदमातरं मानः प्रियास्तन्नो रुद्रयेरिमः मानस्तोपेतनये मान आयुक्तिमानो गोपुमानो अश्वे पुरेरिकः मानो पीरानुद्रभाविनो पधीरेहमितवन्तः सदमितवाहवामहे नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च जयामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् भगवते सात्वतदा शिवाय नमः। महाभिषेकस्नानं समर्पयामि। महाभिषेकस्नानान्ते आत्मनीयं जलं समर्पयामि। पुनः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि बिल्वपत्रैः रुद्राक्षमालान् समर्पयामि। ये तो आज वो है ना हिंदू दोनों समय से वेदाय कृष्णाय गोविन्दाय नमो नमः। स्वस्त्यै नमः। श्रीवेदपुरुषाय नमः। श्रीगुरुभ्यो नमः। श्रीमद्योगीश्वराय नमः। गणपतिगो हवामहे प्रियाणान्त्वा प्रियपतिगो हवामहे निधीनान्त्वा निधिपतिगो हवामहे वासो मम आहमजानि गर्भधमात्वभजा श्रीगर्भधम्मा गायत्री तिष्ठुब्जागत्यानुष्ठुप्पङ्क्यासाः बृहत्कृष्णीहाकामुत्सूचीभिः शम्यन्तकभा द्विपादाश्चातुर्पादाः स्त्रीपादाश्च षट्पादाः विच्छन्दाश्च सच्छन्दाः सूचीभिः शम्यन्तकभा सहस्तोमाः सह छन्दस आवृताः सह प्रमा रेखायाः सप्तदैव्याः पूर्वे मां पन्तामरुदृश्या धीरा अन्वादेभिरेरतियोधारश्मीन्ना जज्जाग्रतो दूरमुदैतिदैवं तादु सुप्तस्यादैवैति दूरङ्गमद्योतिमाद्योतिरे कन्दन्मे मानः श्रीवसङ्कल्पमस्तु ये
शिवसङ्कल्पमस्तु जत्प्रज्ञानामूता चेतो धृतिश्चादियोतिरन्तारामृतं प्रजासु जसमान्नमरेते किञ्चनकर्मकुर्याते तन्मे मानः शिवसङ्कल्पमस्तु जेनेनं भूतं भुवनं भावयत्पारिगहि रामामृतेन सर्वं जेनाजन्यस्तायते सप्ताहोता तन्मे मानः शिवसङ्कल्पमस्तु यस्मिन् वेदाः सामाजो भोगे यस्मिन् प्रतिष्ठिता रतना भाविवाणाः यस्मिंश्चित्तभो सर्वभूतं प्रजानां तन्मे मानः शिवसङ्कल्पमस्तु सुखाराधिरसवानि भजन्मानुकीयान्ते गीयते विशुभक्ताधीन इव प्रप्रतिष्ठन् जानाजिरञ्जाविष्ठन् तन्मे मानः शिवसङ्कल्पमस्तु हरिः ॐ मा सहस्रशीरेखा भूरुकाः सहस्राक्षाः सहस्रपादा सा भूमिभ्यो सर्पादशकृतवाद्यातिष्ठसा गोलम्मा पूरुकन्ये वेदग्नो सर्पन् प्रदभूतन् यच्छाभाव्यं मा भूतामृतवशिये सानुदधन्नेन तिरोहति एतावानस्य महिमातो ध्यायाश्च पूरुकाः पादोश्च वृषभाभूतानि गरिपादस्य वेदन्दिभिः श्रीपादो नवभूतैः पूरुकाः पादस्येह भावत् पुनः तादोऽभ्युगमं व्यगरामत्साशना नाशने अभि ततोऽभिराजजाय तद्भिराजो अधिपूरुषः स जातो तुर्याज्यतापश्चात् भूमिमतो पुनः वृषभाभ्यदया सर्पाहुताः संप्रेतं प्रेगादाज्यं वासोस्तांशगरेर्पायभिजानारण्याग्राम्याश्च तस्माद्यदन्यात् सर्पाहुतहरेचाः सामानि जदनीरे चण्डाघोषि जदनीरे तस्माद्व्याजुस्तस्माद्जाजायत तस्मादुषभा अजायन्त केचो भयादतः गावो हरिनिरे तस्माज्जाता अजाभयः तञ्जन्यं बारेहि पिपरौक्षन् पूरुकञ्जातामगराताः तेन देवा आयजन् प्रसाद्य रेतायश्च यत्पूर्वकं व्यादधोः कातिधा व्याकल्पयन्ताभूतं किमस्यासीत् किं बाहु किमुरूपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृताः वैश्यापद्भ्यामग्शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादगैरजायत ताभ्या आसीदन्तरिक्षग्नो शीर्षोद्योः समवर्तत पद्भ्यां भूनिर्देशाः श्रोत्रात्तथा यो मां कल्पयन् यत्पुरुषेण
सायुधाय स्त्रीः सप्ता सामेधाः कृताः देवाजन्यन्तन्वाना आभदरन् पूर्वब्रह्म सुम्म जलनेन जन्यामाय जन्नदेवास्तानिधन् मारिप्रथमान्यासन्न देहनाकं महिमानः ससन्दायतरा पूर्वे साध्याः सन्ति देवाः अर्भ्याः सम्भृताः वेदवीरसाश्चक्षवातर्मणः समागताग्रे तस्यन्तस्ताभिदादरूपामेति तन्मर्तसि यादेवमाजानामगरे वेदाहमेतं पुरुषं महान्तम द्वितीयाभरणं तमसः परस्तात् तमेव पीडितवाति मृत्यो मेति नान्यः पन्थाभियादेयानाय प्रजापतिश्चरति गर्भे अन्तरजाय आदौ बहुलाभ्यायते तस्या योनिं परिपश्यन्ति धीरास्तस्मिन् धातस्त्रिभुवनानि पृषभा यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न यत् वैवं ब्राह्मणो विद्यात् तस्या देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बाहुरात्रे पार्श्वे नक्षत्रा निरूपमश्विनौ व्यात्तं इषणन्निकाणाहुं महीकाण सर्वलोकं महीकाण हरिः ॐ आशुः शिशानो वेगभो नभीमो धनागणः श्रोभणश्चरिमाणि नाम्मा सङ्क्रन्दनो निमित एकवीरः शतघोषेना अजयितमिन्द्रः सङ्क्रन्दनेना निमिते राजिष्णुना दुत्तारेण दुश्चवनेन विष्णुना तदिन्द्रेण जायता तत्साहतभञ्जुलो नर इगुहस्ते न पुषणा स इगुहस्तैः सानिकं विभ्रुवति सद्गुसृष्टा सायुधा इन्द्रो गणेन सद्गो सृष्टायुस्तोमपावाहु सर्गकराधन्नवा प्रतिहिता वीरस्ता बृहस्पते पत्रिभियारथे नरक्षोहा अपवादमानः प्रभञ्जन् सेनाः प्रभेडो जुधाजयन् समागमेध्यवितारथानां बलविज्ञायस्ता वीराः प्रवीराः सहस्र